यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः
यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यशा अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः
यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः
यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः
यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः यशा इन्द्रो यश अग्निर्यशाः सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तमः। ॐ